निपातु स्वावेशा भवतु देवगोपा ॐ मिषेत्वा जेत्वा वायवस्थदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणा आप्यायध्वमग्न्या इन्द्राय भागम् प्रजावतेरणमीव अयक्ष्मावावस्तेन ईशतमाघशगुंसो ध्रुवा अस्मिन् गोपतौ स्यात् बह्वीर्यजमानस्य पशून् पाहि ॐ आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदः देवानो यथा सदमिद्रिधे असन्नप्रायुवो रक्षितारो दिवे दिवे ॐ देवानां भद्रा सुमतिर्यजोयताम् देवानां रातिरभिनो निवर्तताम् देवानां सख्यमुपसेदिमा वयम् देवान आयो प्रतिरन्तु जीवसे ॐ तमीशानं जगतस्तस्तु षष्पतिम् धियं जिन्वमवसे होमहे वयम् पूषानो यथा वेदसामसद्वृधे रक्षिता पायुरदब्धः स्वस्तये ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुं स्वस्तनोभिर्व्यशेमहि देवहितं यदायुः ॐ आज्ञायाहि वीतये गृणानो हव्यदातये निहोता सत्सिबर्हिषे ॐ त्वमग्ने यज्ञानां होता विश्वेषां हितः देवेभिर्मानुषे जने ॐ एतशप्ताः पर्यन्ते विश्वारूपाणि बिभ्रतः वाचस्पतिर्बला तेषां तन्वो अद्य दधातु मे इति स्वस्ति वाचनम् ॐ शन्न इन्द्राग्ने भवतामवोभिः शन्न इन्द्रा वरुणा रातहव्या शमिन्द्रा सोमा सुविताय शंयोः शन्न इन्द्रा पूषणा वाजसातो ॐ शन्नो भगा शमुना शंसो अस्तु शन्न पुरन्धे शमुसन्तुरायः शन्न सत्यस्य स्वयमस्य शंसः शन्नो अर्यमा पुरजातो अस्तु ॐ शन्नो धाता शमुधर्तानो अस्तु शन्न उरोचि भवतु स्वधाभिः शं रोदसी बृहति शन्नो अद्रिः शन्नो देवानां सुहवानि सन्तो ॐ शन्नो अग्निर्ज्योतिरनीको अस्तु शन्नो मित्रावरुणवश्विनाशं शन्न सुकृतां सुकृतानि सन्तो शन्न ईश्वरो अभिवातु महतः ॐ शन्नो द्यावा पृथिवी पूर्वहूतो शमन्तरिक्षं दृशयेनो अस्तु शन्न ओषधीर्वनिनो भवन्तु शन्नो रजसस्पतिरस्तु जिष्णुः ॐ शन्न इन्द्रो वसुभिर्देवो अस्तु शमादित्येभिर्वरुणा शुशंसः शन्नो रुद्रो रुद्रेभिर्जलाशः शन्नस्त्वष्टाग्नाभिर्यः शृणोतु ॐ शन्न सोमो भवतु ब्रह्म शन्नः शन्नो ग्रामाणा शमुसन्तु यज्ञाः शन्न स्वरुणामितयो भवन्तु शन्न प्रश्वासं वस्तु वेदिः ॐ शन्न सूर्यवृचक्षा उदेतु शन्न शतस्रा प्रतिशो भवन्तु शन्नः पर्वता ध्रुवयो भवन्तु शन्न सिन्धवाशमुसन्त्वापः ॐ शन्नो अदितिर्भवतु वृतेभिः शन्नो भवन्तु मरुतः स्वर्गाः शन्नो विष्णु शमुपूषानो अस्तु शन्नो भवित्रं शं वस्तु वायुः ॐ शन्नो देवा सविता त्रायमाणः शन्नो भवन्तु शसो विभातिः शन्नः पर्जन्यो भवतु प्रजाभ्यः शन्न क्षेत्रस्य पतिरस्तु शम्भुः
ॐ शन्नो देवा विश्वदेवा भवन्तु शं सरस्वती सहदेभिरस्तु शमभिषाचः शमुरातिशाचः शन्नो दिव्याः पार्थिवाः शन्नो अप्याः ॐ शन्नः सत्यस्य पतयो भवन्तो शन्नो अर्वन्ता शमुसन्तु गावः शन्नो ऋभवा सुकृता सुहस्ताः शन्नो भवन्तु पितरो हवेशो ॐ शन्नो अज एकपात् देवो अस्तो शन्नो हिर्बुध्न्याशं समुद्रः शन्नो अपान्नपात् पेरुरस्तु शन्नो पृश्निर्भवतु देवगोपा ॐ इन्द्रो विश्वस्य राजते शन्नो अस्तु द्विपदेशं चतुष्पदे ॐ शन्नो वातः पवतागुं शन्नस्तवतु सूर्यः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवर्षतो ॐ अहनिशं भवन्तु नः शं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्ने भवतामवोभिः शन्न इन्द्रावरुणा राधव्या शन्न इन्द्रा पोषणा वाजसातौ शमिन्द्रा सोमा सुविताय संयोः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ॐ द्यौशान्तिरन्तरिक्षं शान्ति पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वं शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदा शतं जीवेम शरदा शतं शृणुयाम शरदा शतं प्रब्रवाम शरदा शतमधीनाः स्याम शरदा शतं भूयश्च शरदा शतात् ॐ यज्जाग्रतो दूरमुदैति दैवं तदु सुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिव संकल्पमस्तु ॐ येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदधेषु धीराः यदपूर्वं यक्षवन्तः प्रजानां तन्मे मनः शिव संकल्पमस्तु ॐ अनुमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतं प्रजासो यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिव संकल्पमस्तु ॐ येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वं येन यज्ञस्तायते सप्तहोता तन्मे मनः शिव संकल्पमस्तु ॐ यस्मिन् रजः सामयजोषे यस्मिन् प्रतिष्ठिता रथना भाविवाराः यस्मिश्चित्तं सर्वमोदं प्रजानां तन्मे मनः शिव संकल्पमस्तु ॐ सुशारतिरश्वानि वयन्मनुष्या निनीयते भीषुभिर्वाजिन इव हृत्प्रतिष्ठं यदजिरं जविष्ठं तन्मे मनः शिव संकल्पमस्तु ॐ सनः पवस्वशं गवे शं जनाय शमर्वदे शं राजन्नो शधेभ्यः